श्रीगुरुभ्यो नमः। हरिः ओम्। आगमार्थं तु देवानां गमनार्थं तु रक्षताम् उरुघण्टारवन्नित्यं देवताह्वादलाञ्छनम् एष रक्षोहर श्रीमान्तरवासविनाशनः अनेन घण्टामद्भर्तपातजेत्ताम्रोहरम् देहो देवालयः प्रोक्तो जीवो देवस्ताजवः यजेर्ज्ञाननिर्माल्यं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसति स्तम्भैश्च हिमेष्वैः दारीश्चामररत्तराजखचति शोभाभिमण्डितैः तत्रान्नीरविचित्रशङ्खधवनी प्रोद्भासति स्वस्तिः मुक्ताजालविलम्ब्रमण्डवैदेव्यैश्चोपानकैः नानारत्नविमदेश्चकलैरत्तन्दरोभावकम् माणिक्योज्ज्वलदीपदीप्तिरचितैः लक्ष्मीविलासात्परम् ध्यायेन्मण्डपमर्तनेषु कलशैः एवविधं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीन्मादात्रैर्मविधात्रैर्मः दक्षिणद्वारे द्वारश्रीन्मा प्रथण्डार्मः पश्चिमद्वारे द्वारश्रीन्मा जजानमः उत्तरद्वारे द्वारश्रीन्मः शङ्खनिधजैर्मः पुष्पनिधजैर्मः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्मात्यशेष गुरुपारम्पर्यक्रमेण स्वगुरुपादाम्बुजं यावत्तावत् प्रणौमि। आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठ ऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासनाय नमः। प्रत्युत्तया धृता लोका देवीत्वमष्टुना धृता पञ्चधारयवान् देवी पवित्रं गुरुशासनं कूर्मासनाय नमः। अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन सन्दृशवाचन तीक्ष्णदमष्ट्रमहाकाया कल्पान्ततहरोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमर्हसि अपक्रामन्तु भूताद्या सर्वे ते भूमिभानकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ओं शं लं लं यं अस्त्राय ओं गुंगुरुभ्यो नमः। गणपतये नमः। दुर्गाजीवाक्षं क्षेत्रमालानमसं सरस्वतीमामं परमात्मने नमः। प्रणवस्य परब्रह्मर्षिः दैवी गायत्री छिन्नः परब्रह्म परमात्मा देवता प्राणायामि विनियोगः। ओं भूः ओं भुवः ओं स्वः ओं जरः ओं तपः ओं सत्यम् ओमापो ज्योतिर्होतं ब्रह्मभूर्भुवस्वरों ओं नमो नारायणाय। गंगाद्या सर्वतीर्थ्याः सन्निहिताः सन्तु श्रीगंगे श्रीभागीरथी तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतजरीवी स्वस्तिरस्मास्त्रिमानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शृण्वस्त्रिपुरे शञ्चतुष्पदे ओं शान्तिः शान्तिः शान्तिः। आत्मशरीरशुद्धिरस्तु कलशात्रङ्गरिष्ये गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो ध्यान आपाहरादि षोडशोपचारपूजा समर्पयामि। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तरे। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषी भव ठम्ममृते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्राग्रे गङ्गा सरस्वती पाञ्चलिन्दाभ्ये पद्मगर्भाय धीमहि तन्नशङ्खप्रचोदयात् पाञ्चलिन्दाभ्ये पद्मगर्भाय धीमहि तन्नशङ्खप्रचोदयात् पाञ्चलिन्दाभ्ये पद्मगर्भाय धीमहि तन्नशङ्खप्रचोदयात् शङ्करेक्षं कलशोदकेन निक्षिप्य देवस्य मूर्ध्नस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्ये सिद्धन्तोऽयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुधं दहेत्। आत्मने नमः अन्तरात्मने परमात्मने नमः। गन्धपुष्पाक्षतधूपदीपनैवेद्य नमस्कारादि सर्वोपचारपूजा समर्पयामि। नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं त्रिगुणरहितं सद्गुरुं नमामि। अच्युतोऽहं गोविन्दोः शिवशिवः देहो देवालयः प्रोक्तो जीवो देवस्ताजवः यजेर्ज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत्। बोधिपदीपरूपस्थं कर्मसाक्षी विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत्तं सुत्रो भव। दीपाधारचन्द्रान् वा महालक्ष्मी वा षोडशोपचारपूजा समर्पयामि। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे। करिष्यमाणकर्मणः निर्विघ्नैरपरिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः ॐ भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि। आवाहितमहागणपतये नमः। सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादशनामपूजां समर्पयामि। ध्यानं समर्पयामि आवाहनं समर्पयामि पात्रं समर्पयामि अर्घ्यं समर्पयामि आदमनं समर्पयामि स्नानं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धपुष्पाक्षतान् समर्पयामि धूपमाघ्रापयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्नेय सर्वदेवानां धूपोऽयं
प्रतिगृह्यतां धूपमाघ्रापयामि साज्यं त्रिवर्तनयुक्तं वन्देदा योजितं वजा दीपं ग्रहाणदेवेश त्रैलोक्यविरापः दीपं दर्शयामि निवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दसविदारेवता तत्सवितुर्रेण्यं मृगो देवश्रीमहिते योजो रोर्यातथमवर्ते भव सत्यं तुर्तेन वर्षिञ्चामि महागणप्रदेवानिवेद्यार्थे इदं लाजकुटुम्बमहानिवेद्यं प्रथमस्तु अमृतोपस्रमति स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा नवानाय स्वाहा ब्रह्मणे स्वाहा कृपया परिरक्षितां मध्ये मध्ये अमृतमान् इयं समर्पयामि समर्पिता लाजकुटुम्बमहानिवेद्यं विसर्जयामि तृप्तिरस्तु कुम्भोदराय नमः तृप्तिरस्तु सकलाराधनैश्वर्चितमस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् क्षेत्रस्य पतिनामजगं हितेने विनामसि तामश्वं पोषयित्वा सर्वगुणादीर्षे क्षेत्रपालाय नमः वास्तोष्पते प्रतिजानी हिस्मान् स्वापेशो अनमीवो भवानः यत्त्वेवहे प्रतिदन्नो दुरस्वसन्न एधत्युपदे सन्तसुपदे भीमहावास्तोष्पदे विश्वारूपाण्यापिशं सखा आसुषेव एधिनः गणपतिक्षेत्रपालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि ओम सुमुखश्चैकनन्दश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रके दुर्गणाध्यक्षः बालचन्द्रो गजाननः द्वादशीतानि नामानि यः पठेयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निरायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनमुध्यायेत् सर्वविघ्नोपशान्तरे स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वयुस्वतमनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे बृहत्खण्डे महामेरो दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारिष्टसंवत्सराणां मध्ये क्रोधिनामसंवत्सरस्य दक्षिणायने वर्षऋतौ श्रावणमासे कृष्णपक्षेऽद्य अमावास्यायां तिथौ वासरस्तु भूमवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषण विशिष्टायां शुभतिथौ वसिष्ठगोत्रोद्भवस्य रोहिणी नक्षत्रे वृषभराशिजातस्य गणेश कृष्णशम्भोपमादिरेकः हरिष्ठस्थानितः तेषां ग्रहाणां शुभैकादशस्थानवरावृत्यर्थं मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासरज प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषेण इदानीन्तनमनुष्ये द्विजन्मविशेषं प्राप्तवतोः रूपा रवि नामधेयस्य स्वाति नक्षत्रे जातस्य सुप्रीत नामधेयस्य पूर्वाभाद्रा जातस्य साई गौतम नामधेयस्य निष्ठा नक्षत्रे जातस्य दिव्या नाम्न्याः प्राषाढा नक्षत्रे जातायाः पुनराजु नामधेयस्य पुष्या नक्षत्रे जातस्य अन्विका नाम्न्याः पुष्या नक्षत्रे जातायाः महेश नामधेयस्य शतभिषा नक्षत्रे जातस्य हनि आಳ್वा नाम्न्याः धरणी नक्षत्रे जातायाः मनीष नामधेयस्य मघा नक्षत्रे जातस्य इंद्र नामधेयस्य कृतिका नक्षत्रे जातस्य यशस्विनी नाम्न्याः ज्येष्ठा नक्षत्रे जातायाः प्रदीप नाम गगन नामधेयस्य धनिष्ठा नक्षत्रे जातस्य बाबूराज नामधेयस्य हस्ता नक्षत्रे जातस्य मंजुनाथ नामधेयस्य आश्लेषा नक्षत्रे जातस्य प्रेरणा नाम्न्याः चित्ता नक्षत्रे जातायाः हनुमन्त नामधेयस्य पुनर्वसो नक्षत्रे जातस्य गंगाधर नामधेयस्य श्रवणा नक्षत्रे जातस्य ज्ञानेश नामधेयस्य धनिष्ठा नक्षत्रे जातस्य दयानंद रेवप्प नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य नरसिंहमूर्ति नामधेयस्य अनुराधा नक्षत्रे जातस्य हरीश नामधेयस्य पुनर्वसो नक्षत्रे जातस्य जयश्री नाम्न्याः उत्तराषाढा नक्षत्रे जातायाः अश्विनी मिलि नाम्न्याः रेवती नक्षत्रे जातायाः गंगाधर नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य अरविंद नामधेयस्य विशाखा नक्षत्रे जातस्य गणेश नामधेयस्य श्रवणा नक्षत्रे जातस्य हंसप्रिया नाम्न्याः पुनर्वसो नक्षत्रे जातायाः चैता नाम्न्याः रेवती नक्षत्रे जातायाः रक्षा नाम्न्याः पुष्या नक्षत्रे जातायाः शिवसुंदर नामधेयस्य शतभिषा नक्षत्रे जातस्य गोविंदराज नामधेयस्य शतभिषा नक्षत्रे जातस्य बाबू नामधेयस्य शतभिषा नक्षत्रे जातस्य महेश चौहान नामधेयस्य आर्द्रा नक्षत्रे जातस्य ममता नाम्न्याः मघा नक्षत्रे जातायाः प्रशांत नामधेयस्य शतभिषा नक्षत्रे जातस्य यतीश नामधेयस्य कृतिका नक्षत्रे जातस्य शशिकुमार नामधेयस्य स्वाति नक्षत्रे जातस्य कृतिक नामधेयस्य रोहिणी नक्षत्रे जातस्य सुवर्णा नाम्न्याः पूर्वाषाढा नक्षत्रे जातायाः अंबिका नाम्न्याः
कृतिकानक्षत्रेजाताजः स्वामी BL नामधेयस्य आर्द्रानक्षत्रेजातस्य नागरत्नानां यः अनुराधानक्षत्रेजाताजः दिनेश नामधेयस्य पूर्वाभाद्रानक्षत्रेजातस्य चंद्रशेखर नामधेयस्य कृतिकानक्षत्रेजातस्य शंकरमूर्ति नामधेयस्य पूर्वाफल्गुनीनक्षत्रेजातस्य पुष्य श्रीनाम्न्याः पुष्यानक्षत्रेजाताजः रोहित नामधेयस्य चित्तानक्षत्रेजातस्य नागप्रभानाम्न्याः आश्लेषानक्षत्रेजाताजः तेजश्रीनाम्न्याः विशाखानक्षत्रेजाताजः सचिन कुमार नामधेयस्य धृष्टानक्षत्रेजातस्य रोहिदास नामधेयस्य स्वातिनक्षत्रेजातस्य नागेन्द्रप्प नामधेयस्य अश्विनक्षत्रेजातस्य रमेश नायक नामधेयस्य शतभिषानक्षत्रेजातस्य लोकेश पूजारी नामधेयस्य भरणीनक्षत्रेजातस्य सतीश नामधेयस्य भरणीनक्षत्रेजातस्य नळिनानाम्न्याः अनुराधानक्षत्रेजाताजः ताके भानुप्रकाश नामधेयस्य मूलानक्षत्रेजातस्य चंदन नामधेयस्य श्रीनक्षत्रेजातस्य विठ्ठल नामधेयस्य स्वातिनक्षत्रेजातस्य परिमला चौहान नामधेयस्य उत्तराभाद्रानक्षत्रेजातस्य कृति नाम्न्याः पूर्वाषाढानक्षत्रेजाताजः रवि नामधेयस्य चित्तानक्षत्रेजातस्य संतोष नामधेयस्य शतभिषानक्षत्रेजातस्य हेमंत देवय्य नायक नामधेयस्य पुष्यानक्षत्रेजातस्य बिन्दुश्रीनाम्न्याः मूलानक्षत्रेजाताजः विश्वराज नामधेयस्य रोहिणीनक्षत्रेजातस्य अभिलाष निंबाळकर नामधेयस्य उत्तराषाढानक्षत्रेजातस्य कुंदुकुरी शशिकुमार नामधेयस्य पुनर्वसो नक्षत्रेजातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्यविजयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विध फलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं विशेषतः सर्वेषाम् आस्तिक भक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत् क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत् सुषुप्ति अवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः काम क्रोध लोभ मोह मदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्या सुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां सवरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रज्ञाजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवृक्षच्छेदधान्यरौप्यवरुस्तेजशूद्रप्रेष्यत्व अन्त्यहीन सख्य सुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषण क्षेत्रहरणादि आतताजित्वदोष परिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्ध भक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकरण निमित्तानां महापातकानाम् अधिपातकानाम् उपपातकानाम् उपपातकानां संकलीकरणानां मलिनीकरणानाम् उपात्रीकरणानां यातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्र प्रसारसिद्ध्यर्थं शरीरे वर्तमान वर्तिष्यमान समस्त रोगपीठपरिहार द्वारा क्षिप्र आरोग्य सिद्ध्यर्थम इष्टदेवता कुलदेवता प्रसाद सिद्ध्यर्थम प्रसादेन करिष्यमाण कर्मणः अतिशय फल सिद्ध्यर्थम परे कृत क्रियमाण करिष्यमाण सकल मंत्रतंत्र यंत्रौषध विषचूर्ण प्रयोग कृत्यादविद सकल उपद्रव शांत्यर्थम आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रय निवर्त्यर्थम गृहे वसतां विपदां चतुष्पदां च धीरोग्य शताजुष्यर्थम पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संपत् समृद्ध्यर्थम श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थम श्री बसवेश्वर क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थम श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रसार सिद्ध्यर्थम श्री परमेश्वर प्रीत्यर्थम अतिरुद्र महायाग महाप्रायश्चित्त मंगल शिवाराधनं च करिष्ये अक्षरकोटि भजज्ञाराधनं कर्म करिष्ये इदानीं शिवाराधनं कर्म करिष्ये निर्विघ्नेन परिसमाप्त्यर्थं गणपति प्रार्थनं करिष्ये ओम भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शांति शांति शांति। नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थलंबोदराजीकरन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। महागणपतये नमः। प्रार्थनां समर्पयामि। ओम
नमो हिरण्यबाहवे सेनान्ये दिशाञ्जवदते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीपदे पथीनां मृते नमो नमो बभ्रुषाय व्याधिने मृते नमो नमो हरिकेशायोपवीतिने पुष्टानां मृते नमो नमो भवस्तहेत्ति जगतां मृते नमो नमो रुद्राजात्ताविने क्षेत्राणां पतये नमो नमः श्रीकाजाहिजाजवनानां मृते नमो नमो रोहिताय स्थपतये वृक्षाणां मृते नमो नमो मन्त्रिणे वाणिजारक्षाणां मृते नमो नमो भुवन्तदेवारिवस्त्रायूषधीनामृते नमो नमः उच्चैर्घोषाया क्रन्दजते वृत्तीनामृते नमो नमः कृष्णवीताजिधामृते सत्त्वानां पतये नमः नमः सहमानाजिर्व्याधिराव्याधिनीनामृते नमो नमः ककुभाजनिषङ्गिने एनानां पतये नमो नमो निषङ्गिण इषुदिमते तस्कराणामृते नमो नमो पञ्चते परिपञ्चते स्ताजूनामृते नमो नमो चेतने प्रतिराजारण्यानामृते नमो नमः सकाविभ्यो इघागुं सद्भ्यो मुष्टदामृते नमो नमो सिमद्भ्यो नक्षञ्जरद्भक्तगन्तानामृते नमो नमः उष्णीष्णे गिरिचराजकुलुञ्जानामृते नमो नमः इषुवद्भ्यो तन्वाभिभ्यष्टमो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यस्तमो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तमो नमो नमो स्यद्भ्यो विद्यद्भ्यस्तमो नमो नमः आसीनेभ्यश्चदानेभ्यस्तमो नमो नमः सुपद्भ्यो जाग्रद्भ्यस्तमो नमो नमः शिक्षद्भ्यो तावद्भ्यश्च ओ नमो नमः सभाभ्यः सभापतिभ्यस्तमो नमो नमः अश्वेभ्योऽश्वपतिभ्यस्तमो नमः नम आव्याधिनीभ्यो विद्यन्तेभ्यस्तमो नमो नमः उगणाभ्यस्तगंहतेभ्यस्तमो नमो नमः वृक्षेभ्यो वृत्सपतिभ्यस्तमो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तमो नमो नमः वृभ्यो गणपतिभ्यस्तमो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च ओ नमो नमो महद्भ्यः कुल्लकेभ्यस्तमो नमो नमो रथिभ्यो रथेभ्यश्च ओ नमो नमो रथेभ्यो रथपतिभ्यस्तमो नमो नमः सेनाभ्यः सेनानिभ्यश्च ओ नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च ओ नमो नमस्तक्षभ्यो तथाकारेभ्यश्च ओ नमो नमः पुराणेभ्यः कुर्माणेभ्यश्च ओ नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च ओ नमो नमः इषभृभ्यो तन्नगरभ्यश्च ओ नमो नमो मृगजुभ्यश्च ओ नमो नमः श्वभ्यश्च ओ नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवद्दिने च व्युक्तकेराय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय च शुभते च नमो ह्रस्वाय च मापनाय च नमो बृहते च ऋषीजसे च नमो वृद्धाय च संवर्धने च नमो अग्रिजाय च प्रथमाय च नमः आसवेकाजनाय च नमः शीघ्रजाय च दीर्घ्याय च नमः ऊर्व्याय च नमः शून्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च प्रदाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः श्रोत्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च नवसान्याय च नमोज्ञाय च गच्छाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च अवधिन्विते च नमो ब्रह्मिणे च परोथिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दुष्टवे च प्रवृषाय च नमो दूताय च प्रेताय च नमो ऋषिगणे च सुरिपते च नमस्तीक्ष्णे च वेदायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशिन्ताय च नमः कूप्याय च नावट्याय च नमो वर्षाय च वृष्याय च नमो मेघ्याय च विद्युत्याय च ईद्याय च प्याय च नमो वात्याय च रेष्याय च नमो वास्तव्याय च मास्तुवाय च नमस्तोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमोग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हन्यसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च नमोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च आर्याय च नमः प्रतरणाय च गोत्रणाय च नमः आताद्याय च आद्याय च नमः षष्ट्याय च भेन्याय च नमः सिखत्याय च प्रवाक्याय च नमः हिरण्याय च प्रमथ्याय च नमः किंशराय च क्षेणाय च नमः कवृतने हुलस्ते नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च यक्वरेष्ठाय च नमो हृदय्याय च निवेश्याय च नमः पागुंसव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लोलप्याय च नमः ऊर्व्याय च सौम्याय च नमः पर्ण्याय च वर्णहृद्याय च नमो गुणमाणाय च विघ्नते च नमः आक्षिरते च प्रक्षिरते च नमो वक्किलिकेभ्यो देवानागंहृदयेभ्यो नमो क्षीणकेभ्यो नमो जन्मकेभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः ॐ शान्तिश्शान्तिश्शान्तिः ॐ सहस्राणि सहस्रनामाहुवोस्तव हेतजः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रशोणे रुद्राणि भूम्यां तेषागं सहस्रजोतने वधन्वार्मसि ॐ भूर्भुवस्वरों
साम्ब सदाशिवरुद्राय नमः आवाहयामि आवाहित साम्ब सदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये। ओम नमो भगवते रुद्राय हरि ओम नमस्ते रुद्रपञ्जप उतो दशवे नमः नमस्ते अस्तुहन्वने बाहुभ्यां हृदे नमः यात ईशु शिवतमा शिवं भूतेरोः शिवाचरव्या जातवतजातोरुद्रमणया याते रुद्रशिवातरोर्होदापापकाशिने प्रजानस्त्रवाचन्दपजा गिरिशं तापिजाकषीः यामीशं गिरिशन्तहस्ते पपुरुषस्तवे शिवाङ्गिरित्कृताङ्कुरुमाहिकं श्रीस्पृहं जगत् शिवे नवतसा त्वा गिरीशाच्छामदामसि यथातस्त्रवमिज्जगतयक्षमकं सुमना असत् अध्यबोधदधिवक्ता प्रथमो नैव्योऽभिषक् हेयश्च सर्वा अष्ट यातुधान्यः असौ यस्ताम्रो अरुण उत बभ्रसुमङ्गलः एते भागं रुद्रा अभितो दिक्षुश्रिताः सहस्रथो वैशाखं हेड इमहे असौ यो वसत्पतिनीलग्रीवो विलोकः उतीरं गोपादशन्नगरहन्वहार्यः उतीरं विश्वाभूतारितष्टोलयातिरः नमो अस्तु नीलग्रीवादसहस्राख्याय अथोजे अस्तहत्वारोहन्तेभ्यो करन्नवः प्रमुञ्च धन्दनस्त्वभुजोरार्तयोर्ग्यां याश्च ते हस्त इषवः पराता भगवोऽप अवतत्यधतस्त्वकं सहस्राक्षरवेषुधे निशीर्यशल्यानां मुखा शिवो नः सुबला भव विद्यं धनुष्कवर्तिनो विशल्योपानवागुम् उत अनेकन्नस्तेडव आभुरश्रीरङ्गते यातेः धर्मीढुष्टमहस्ते भवतेद्रोः यास्मान विश्वतत्त्वमयक्षुरावृद्भुजा नमस्ते स्वायुधा जातासुताय दृष्टवे उभाभ्यां वैर्भो बाहुभ्यान्तवधन्दने परितेदन्दनो हेतरस्मान् वर्णक्तो विश्वतः अथो यशुतिस्तभारेऽस्मिन्निषेहितं शम्भवे नमः नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय लकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हृन्नमाहवे सेनान्ये दिशान्दवर्तेर्मोर्व वृक्षेभ्यो हृकेशेभ्यः पशूनामृतैर्मोर्मस्वस्मिन्राज ऋषीपते पथीनामृतैर्मोर्म पुरुषादित्याधनेत्तामृतैर्मोर्म हरिकेशाजोपवीतने पुष्टानामृतैर्मोर्म भवस्य हेत्ये जगतामृतैर्मोर्म रुद्रायात दाविने क्षेत्रानामृतैर्मोर्म सूतायाहञ्चाजवनानां पतजैर्मोर्म रोहिताय स्थपतजैर्ख्यानामृतैर्मोर्म मन्त्रणे वाणिजातकक्षानामृतैर्मोर्म भुवन्तदेवारिवत्सराय औषधीनामृतैर्मोर्म चैर्घोषाजाक्रन्ददेवतीनामृतैर्मोर्म कृष्णवीताजधामते सत्वनां पतजै नमः नमः सह बाणादित्याधिनाद्याधिनीनामृतैर्मोर्म कुकुभाय निषङ्गिणे स्त्रीणानामृतैर्मोर्मो निषङ्गिण ईशोधिमतेरस्करानामृतैर्मोर्मो विन्दुरेवृन्दुरयस्ताजूनामृतैर्मोर्मो निषेरवे परिचरायारण्यानामृतैर्मोर्म स्त्रकादिभ्यो दिशागुम्भ्यो विश्रामृतैर्मोर्मो सुमभ्यो नक्तञ्जरद्भ्यः प्रगन्धानामृतैर्मोर्म इषुमद्भ्यो दन्वादिभ्यश्च पौरमोर्म आनेभ्यः प्रतिदधानेभ्यश्च पौरमोर्म आयच्छद्भ्यो विसृजद्भ्यश्च पौरमोर्मोऽस्यभ्यो विद्यद्भ्यश्च पौरमोर्म आसीनेभ्यश्च दानेभ्यश्च पौरमोर्म सुपद्भ्यो जाग्रद्भ्यश्च पौरमस्तिष्ठद्भ्यो धावद्भ्यश्च पौरमोर्म सभाभ्यश्च भावभ्यश्च पौरमोर्म अश्वेभ्योऽष्टपदिभ्यश्च भो नमः नम आद्याधिनेभ्यो विद्येभ्यश्च पौरमोर्म गुणाभ्यश्च मदेभ्यश्च पौरमोर्मोक्षेभ्यो स्वरिभ्यश्च पौरमोर्म व्रातेभ्यो व्रातपदिभ्यश्च पौरमोर्म गणेभ्यो गणपतिभ्यश्च पौरमोर्म विरूपेभ्यो विश्वरूपेभ्यश्च पौरमोर्म महद्भ्याक्षुल्लकेभ्यश्च पौरमोर्मोर्थिभ्यो रथेभ्यश्च पौरमोर्म रथेभ्यो रथपदिभ्यश्च पौरमोर्म सेनाभ्यश्च पौरमोर्मः क्षत्रभ्यः सङ्ग्रहेतभ्यश्च पौरमोर्मस्तक्षभ्यो रथकारेभ्यश्च पौरमोर्मक्रालेभ्यः कर्मारेभ्यश्च पौरमोर्मः सञ्जिष्टेभ्यो ऋषादेभ्यश्च पौरमोर्म इषुभ्यो धन्नकृभ्यश्च पौरमोर्म मृगजुभ्यः स्वनिभ्यश्च पौरमोर्मश्वभ्यश्च वदिभ्यश्च पौरमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेराय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो वीक्षवाय च सुपतये च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च वर्धने च नमो अग्रजाय च प्रथमाय च नमः आसवेजातिराय च नमः शीघ्रयाय च शीघ्राय च नमः ऊर्जाय च वस्पन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वाय च वरदाय च नमो मध्यमाय च अपगताय च नमो दशन्याय च बुद्ध्याय च नमः श्रोभ्याय च प्रतिसर्याय च नमो याम्याय च दक्षेम्याय च नमः उहुपर्याय च कल्याय च नमः श्लोक्याध्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः
आशुषे आशुरथाय नमः शूराय तावभिन्नते नमो वर्मिणे तमरोधिरे नमो भिन्मिने कवचने नमः श्रुताय तश्रुतसेनाय नमो दन्दुभ्याय दाहनम्याय नमो दस्तवे तप्रवृषाय नमो दूताय तप्रहिताय नमो निषङ्गणे ते श्रीमते नमस्तीक्ष्णे वेदाय गुणे नमः स्वायुधाय सुगन्धरे नमः श्रुत्याय तवत्याय नमः साक्ष्याय दीप्याय नमः सूर्याय सरस्याय नमो नाभ्याय तवैहिताय नमः सूक्त्याय दावत्याय नमो वर्षाय दावर्षाय नमो मेघ्याय तविद्युत्याय नमः एभ्याय दास्याय नमो स्वात्याय तरेभ्याय नमो नास्त्याय नमः सुवाय नमः सोमाय रुद्राय नमः साम्राय दारुणाय नमः शङ्गाय पशुपतये नमः उग्राय भीमाय नमो देवताय दूरेवताय नमो हन्द्रे हन्यसे नमो क्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे नमः योभवे नमः शङ्कराय मयस्कराय नमः शिवाय शिवधराय नमः तीर्थाय कोल्याय नमः पाद्याय पाद्याय नमः पुत्रनाय पौत्रनाय नमः आताज्ञाय दाभ्याय नमः शिष्याय भेन्याय नमः श्रीगत्याय प्रवाह्याय नम इरण्याय प्रवत्याय नमः शिवंजुलाय दक्षिणाय नमः प्रवर्धने पुलस्ते च नमो गोष्ठ्याय गृह्याय नमः सत्याय गेष्ट्याय नमः साक्ष्याय गह्वरेष्ठ्याय नमो अहृदय्याय वेष्ट्याय नमः ताकुम्भुत्याय रजस्याय नमः शिष्याय हरित्याय नमो लोप्याय गौरप्याय नमः ऊर्याय सुभुम्याय नमः प्रज्ञाय पर्णगद्याय नमो गुणमानाय विघ्नते नमः आक्षते प्रक्षिते नमो वस्तुकेभ्यो देवानागुंहृदेभ्यो नमो क्षीणकेभ्यो नमो विष्णुकेभ्यो नमः आनिर्हतेभ्यो नमः आनिष्केभ्यः द्रापे अन्धसत्पदे दरिद्रन्नीरलोहिता येषां पुरुषाणां येषां पशूनाम् अभेत्मा रूपो येषां चिन्तनामोदय या ते रुद्रशिवातनो शिवा विश्वाः भेषति शिवा रुद्रस्य भेषति तदारोपणदिवसे इदागुं रुद्राय प्रभेकवर्तने क्षरद्वीराज प्रभरामहे पतिं यथा रश्मसत्युपदे विष्णुं पुष्पङ्ग्रामे अस्मिन्ननातुरम् विडानोरुद्रोदरो वयस्तधिक्षद्वीराय नमसाविधेवते आरात्ते गोघ्नउतमोर्हघ्ने क्षरद्वीराय नमस्ते ते अस्तु रक्षाचनो अधिजदेव प्रोक्ष्यधादर्शनं मयुच्छद्विरः सुहिश्रुतङ्गर्तुभुञ्जवारं मृगन्नभीममुपहस्तमुग्रं क्रीडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्मरित्रेधस्वर्मदिरघायोः अवस्थिरामगवत्स्थनश्वमेध्यस्तोकायतनजारविडया नीजुष्टमशिवतमशिवो न स्मराभव परमेर्क्ष आयुधं विधाजकृत्तिम्मदान आतरविनाकं बिभ्रदागहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोन्यपस्तन्निवपन्ताः सहस्राणि सहस्रदावाकुवोस्तमहेतजः तासामीशानो भगवः पराचीरामुखाकृति सहस्राणि सहस्रशोषे रुद्रादिभूम्यां शेषागुं सहस्रजोदने वसन्वार्मसि अस्मन्महत्यरणे अन्तरिक्षे भवाधि नीलग्रीवाश्रीकण्ठा श्रुवाधाक्षरातराः नीलग्रीवाश्रीकण्ठा जगुं रुद्रा उपश्राः ये वृक्षे वृत्तिञ्जना नीलग्रीवाविलोहिताः ये भूतानामधिपरजोभिकासः कवर्तिनः ये अन्येषु विद्यन्ति पात्रे रोचनान् ये पथां प्रतिरक्षैलप्रदादिचिरः ये तीर्थान् प्रतरन्दभिकावन्तोरखण्डिनः एतावन्दस्य भोजागुंसस्य दिशो रुद्राविदस्थिरे तेषागुं सहस्रजोदने सन्वारिमसि नमो रुद्रेभ्यो जय पृथिव्याङ्गे अन्तरिक्षे जयद्विजेशां सम्पातो परशदशवस्तेभ्यो दशप्राचेर्दश दक्षिणा दशप्रदेशेर्दशोदीर्दशोर्द्वास्तेभ्यो नमस्ते नो प्रडयन्तु तेजं दृष्टोजस्तोत्वे स्थितं ओजम्भैरदामि हर नमः पार्वतीपदे हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवबन्धनान् मृत्योर्मुक्षीमावृतात् एते सहस्रमहितं पाशा मृत्योभृत्याजहन्तवे तान् यज्ञस्य भाजनासर्पानवेदामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय मृत्युर्मे पाहि सदाशिवो त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् ॐ शान्तिः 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 महाभिषेकस्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धान् समर्पयामि अक्षतान् समर्पयामि पुष्पाणि च समर्पयामि नम पूजां करिष्ये ओं वामाजी नमः ज्येष्ठाजी नमः रौद्री नमः कालिनी नमः करविकलनी नमः बलविकलनी नमः बलप्रमथन्ये नमः मनोन्मन्ये नमः नवशक्तिपूजां समर्पयामि ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगवत्त्वपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं तामज्ञपरमेश्वर अरण्याविवहव्यासं मूर्त्याम् आवाहयाम्यहम् ॐ भूर्भुवः स्वरों सशक्तिसाङ्गसायुधवाहन
सपरिवार सर्वालंकार भूषित श्री सांब सदाशिवत्रां भूर्भुवस्वरोम आवाह्यामि आवाहितो भव समस्थापितो भव सन्निहितो भव निरुद्धो भव वदन्तो भव प्रतीको भव व्याप्तो भव स्फुरन्नमरो भव क्षमस्वा सान्निध्यं कुरु ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेवर्षिः पङ्कश्चन्द्रः सदाशिवरुद्रो देवता बिभ्रद्रोर्भिकुठारं मृगमभजपरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसितनिरजो व्याघ्रधर्मात्तमासाः येजो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः त्र्यक्षः कोटिनकोटि घटितधोनरोत्तिष्करोत्तुङ्गमौलिः ॐ लं पृथिव्यात्मनेर्मगन्धमुप्यामि आकाशात्मनेर्मपुष्पमुप्यामि वायुवात्मनेर्माधूपमुप्यामि ठम् अमृतात्मनेर्म नैवेद्यमुप्यामि संसोमात्मनेर्म ताम्बूलं समर्पयामि गन्धार्पिजोपचार्यम्भूज्य सकलाराधन ईश्वरमस्तु द्वादशनामपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि साम्बसदाशिवरुद्राय नमः महागणाधीश्वराय नमः ध्यानम् आवाहनं पाद्यं मर्घ्यं माधवं स्नानमस्नौ धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्नेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं त्रिवर्तनयुक्तमन्निधा योजितं मया दीपं ग्रहाणदेवेशा तैलोक्यर्पितावः दीपं दर्शयामि निवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् ठम् अमृती भव सत्यं वर्तेन परिषिञ्चामि महागणाधीश्वराय नमः साम्बसदाशिवरुद्राय नमः नैवेद्यार्थैनं नालिकेरखण्डं च नादगुडन्तमहानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्रवसे स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया गृह्यतामध्यमृतपानीयं समर्पयामि साम्बसदाशिवरुद्राय नमः महागणाधीश्वराय नमः समर्पित नालिकेरखण्डं च नादगुडन्तमहानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिक पुण्यबलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने विनियोगः ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय मे नमो नमः भवे भवेनातिभवे भवस्ववां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलाय नमो बलप्रार्थनाय नमो नमोत्तराय वेतनोद्यावा पृथिवी अगुंभसत्पाताम् अम्बसदाशिवरुद्रावः महागणाधीश्वरावः वेदोक्तकर्पूरमङ्गलनीराजदीपं दर्शयामि रक्षान्धारयामि ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीरसादनं श्रीविघ्नेश्वराय नमः ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः राजाधिराजाय प्रसख्य साहिने
नमो भजं वै श्रवणाय कुम्भे समे कामाय बह्यं कामेश्वरो वै श्रवणो दधातु कुबेराज वै श्रवणाय महाराजाय नमः परिजाप्त्यानन्दराजाय सर्वस्तोमोतिरात्र उत्तममहद्भवति सर्वस्याप्ति सर्वस्य जित्ति सर्वमेव तेनाप्नोति यो वेदादौ स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतनेन स्याजः परस्य महेश्वरः यानि कानि च पापानि सम्मान्तर्गतानि च तानि विनश्यन्ति प्रदक्षिणपरे पापोऽहं पापात्मा पापसम्भवः त्राहि मां कृपया देवशरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजाः समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभद्राय नमः कृत्तिवासनाय नमः कापाङ्गनाथनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्थिवव्रताय नमः रुद्राय नमः शिवाय नमः प्रसन्नपूर्णार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः जगन्नाथाय नमः लम्बोदराय नमः विकटाय विघ्नहाराय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भारतन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूर्णार्घ्यं समर्पयामि यस्य स्मृत्यादनामुक्त्या पूजा चक्रियादिषु न्यूनं सम्पूर्णतां सद्यो वन्देतमच्युतम् इतः पूर्वं प्राणबुद्धिदेह धर्माधिकारतः जाग्रत्स्वप्नवस्थासु मनसा वाचा कर्मणास्ताभ्यां मध्यामतरेण यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा रसेन्द्रियैर्वाध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयताम् तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशः प्रज्ञा विद्यां बुद्धिं श्रियं बलम् आयुष्यं देहमारोग्यं देहि मे परमेश्वर ॐ इडा देवभूर्मनुर्यज्ञनेर्बृहस्पतिरुक्था बदारिषकं श्रीरद्विश्वे देवास्तु उक्तवाचः पृथिवीमा तर्वामाहिकं श्रीर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभाजी पितरोर्वदन्तु ॐ शान्तिः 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 हरिः ॐ